अथ तृतीयः सर्गः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः। निशिलङ्काम् महासत्त्वो विवेश कपिकुञ्जरः। रम्यकाननतोयाढ्याम् पुरीम् रावणपालिताम् शारदाम्बुधरप्रख्यैर्भवनैरुपशोभिताम् सागरोपमनिर्घोषाम् सागरानिलसेविताम् सुपुष्टबलसम्पुष्टाम् यथैव विटपावतीम् चारुतोरणनिर्यूहाम् पाण्डुरद्वारतोरणाम् भुजगाचरिताम् गुप्ताम् शुभाम् भोगवतीमिव ताम् सविद्युद्घनाकीर्णाम् ज्योतिर्गणनिषेविताम् चण्डमारुतनिह्रादाम् यथा चाप्यमरावतीम् शातकुम्भेन महता प्राकारेणाभिसंवृताम् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैदूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैराजतामलपाण्डुरैः वैदूर्यकृतसोपानैः स्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्घुष्टैराजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः परिनादिताम् वस्वोकसारप्रतिमाम् समीक्ष्य नगरीम् ततः खमिवोत्पतिताम् लङ्काम् जहर्ष हनुमान् कपिः ताम् समीक्ष्य पुरीम् लङ्काम् राक्षसाधिपतेः शुभाम् अनुत्तमामृद्धिमतीम् चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या दर्शयितुम् बलात् रक्षिता रावणबलैरुद्यतायुधपाणिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयम् भवेद्भूमिर्मैन्दद्विविदयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य कपिमुख्यस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहो राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रान्तमभवत्प्रीतिमान् कपिः ताम् रत्नवसनोपेताम् गोष्ठागारावतंसिकाम् यन्त्रागारस्तनीमृद्धाम् प्रमदामिव भूषिताम् ताम् नष्टतिमिराम् दीपैर्भास्वरैश्च महाग्रहैः नगरीम् राक्षसेन्द्रस्य सददर्श महाकपिः अथ सा हरिशार्दूलम् प्रविशन्तम् महाकपिम् नगरी स्वेन रूपेण ददर्श पवनात्मजम् सा तम् हरिवरम् दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृता ननदर्शना पुरस्तात्तस्य वीरस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजम् कस्त्वम् केन च कार्येण इह प्राप्तो वनालया कथयस्वेह यत्तत्त्वम् यावत् प्राणाधरम् तिते न शक्यम् खल्वियम् लङ्का प्रवेष्टुम् वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अथ तामब्रवीद्वीरो हनुमानग्रतस्थिताम् कथयिष्यामि तत्तत्त्वम् यन्माम् त्वम् परिपृच्छसे का त्वम् विरूपणयना पुरद्वारेव तिष्ठसे किमर्थम् चापि माम् क्रोधान्निर्भर्त्सयसि दारुणे हनुमद्वचनम् श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनम् क्रुद्धा परुषम् पवनात्मजम् अहम् राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम् न शक्यम् मामवज्ञाय प्रवेष्टुम् नगरीमिमाम् अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया
अहम् हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि अतस्ते कथितम् मया लङ्काया वचनम् श्रुत्वा हनूमान् मारुतात्मजः यत्प्लवान् स हरिश्रेष्ठः स्थितः शैल इवापरः सताम् स्त्रीरूपविकृताम् दृष्ट्वा वानरपुङ्गवः आबभाषेऽथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीम् लङ्काम् साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परम् कौतूहलम् हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनम् हि मे तस्य तद्वचनम् श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यम् बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यम् ह्यद्यते द्रष्टुम् पुरीयम् वानराधमा ततः स हरिशार्दूलस्तामुवाच निशाचरीम् दृष्ट्वा पुरीमिमाम् भद्रे पुनर्यास्ये यथागतम् ततः कृत्वा महानादम् सा वै लङ्का भयङ्करम् तलेन वानरश्रेष्ठम् ताडयामास वेगिता ततः स हरिशार्दूलो लङ्कया ताडितो भृशम् ननादसु महानादम् वीर्यवान् मारुतात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजघानैनाम् हनुमान् क्रोधमूर्च्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयम् कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् वीरस्ताम् दृष्ट्वा विनिपातिता कृपाम् चकार तेजस्वी मन्यमानस्त्रियम् च ताम् ततो वैभृशमुद्विग्ना लङ्का सा गद्गदाक्षरम् उवाचागर्वितम् वाक्यम् हनुमन्तम् प्लवङ्गमम् प्रसीदसु महाबाहो त्रायस्व हरिसत्तमा समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहम् तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहम् त्वया वीरविक्रमेण महाबला इदम् च तथ्यम् शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयम् स्वयम्भुवा दत्तम् वरदानम् यथा मम यदा त्वाम् वानरः कश्चिद्विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयम् रक्षसाम् भयमागतम् स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयम्भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तम् राज्ञस्तु रावणस्य दुरात्मनः रक्षसाम् चैव सर्वेषाम् विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठपुरीम् रावणपालिताम् विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि प्रविश्य शापोपहताम् हरीश्वरपुरीम् शुभाम् राक्षसमुख्यपालिताम् यदृच्छया त्वम् जनकात्मजाम् सतीम् विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः।